पूजयामि ओं भूर्भुवस्वः ईशान्यं सांगं साजनं सवाहनो पत्नी पुत्रपरिवार समेतं ईशान्य दिग्भागे ऐशान्यं दिक्पालकमावाहयामि स्थापयामि पूजयामि सर्वेभ्यो महाजनेभ्यो नमः इंद्रादि अष्टदिक्पालकदेवता सहित ये नवग्रहदेवता नमः अंतर्जत ध्यायामि ध्यानं समर्पयामि आवाहयामि आवाहन समर्पयामि नवग्रहदेवता नमः नवरत्नगजदा सिंहासनं समर्पयामि नवरत्नगजदा सिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमन्यं शुद्धोदकस्थानं समर्पयामि ज्येष्ठाय नमः वस्त्रार्धम् अक्षरान् समर्पयामि श्रेष्ठाय नमः उपवेदार्धम् अक्षरान् समर्पयामि रुद्राय नमः आभरणार्धम् अक्षरान् समर्पयामि अलङ्करणार्धम् अक्षरे पूजयामि भवाय देवाय नमः शर्वाय देवाय नमः भवाय देवाय नमः शर्वाय देवाय नमः ईशान देवाय नमः पशुपते देवाय नमः रुद्राय देवाय नमः उग्राय देवाय नमः भीमहतो देवाय नमः नवग्रह देवता समस्त राजोपचार भक्त्योपचार शक्त्योपचार पूजां समर्पयामि बलाय नमः दोपमाग्रापयामि अवे अग्रतुलु वनस्पति నువ్వు తీయటమే వాళ్ళు పనాలు చేస్తుంటుంది పని చేయి వనస్పతిర్భవేర్యే నానాగంధేశుతంజరః అగ్రయ సర్వదేవానాం ధూపోయం ప్రతిగృహ్యతాం బలాయ నమః ధూపమాగ్రాపయామి సాధ్యం రండి సార్ ఈ దీపం ఎదురుగా సాధ్యం ద్రవ్యక్తిం యుక్తం అదే పరం చేయించు ఆర్తపురం పెట్టావా సాధ్యం ద్రవ్యక్తిం యుక్తం వండినా యోజితం ప్రియం గృహాన మంగళం దీపం త్రైలోక్య నిమిరామః మీరు కూడా साध्यं द्रव्यक्तिं युक्तं वन्निना योजितं प्रियं गृहान मंगलं देवं त्रैलोक्यनिमरापः भर्त्या देवं रयत्याम देवाय परमात्मने महिमान् नरकाद्घोर दिव्यज्योतिर्नमोऽस्तुते साक्षात् देवं दर्शयामि धूपदीपानन्तरं दाचमन्यं समर्पयामि नैवेद्यं ओं भूर्भुवस्सवः ओम आपोहिष्टामयोपवस्थान ऊर्ज्यतरातन महिरणदक्षिणेयोऽवस्य परमोर्धस्य माजेदेहनः उषतेर्वमादरहर स्मारङ्गमामव यस्सक्षज जन्मद आपो जनयराजनः मुझकी से आपोहिष्टामयोपवस्थान ऊर्ज्यतरातन महिरणदक्षिणेयोऽवस्य परमोर्धस्य माजेदेहनः उषतेर्वमादरहर स्मारङ्गमामव यस्सक्षज जन्मद आपो जनयराजनः नैवेद्यं ओम आर्बिट नैवेद्यं ओम भूर्भुवस्सवः तच्चवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् सत्यं दत्तेन परिषिञ्जामि अमृतमस्तमृतोपस्तरणमसे इन्द्रादष्टदिक्पालकदेवता सहित नवग्रहदेवता सहित सकल परिवार देवता जन्मः नारिकेल कदलीफल अमृतवर्णनैवेद्यं समर्पयामि ओम प्राणाय स्वाहा अपनाय स्वाहा यानाय स्वाहा वदनाय स्वाहा समनाय स्वाहा ब्रह्मणे स्वाहा मध्य मध्य पानीय समर्पयामि हस्तौ प्रक्षालयामि पाददार्पयामि मनान्मताम्बूलासनं अक्षरान् समर्पयामि नीराजनं दर्शयामि